नमस्ये पुरुषं त्वाद्यमीश्वरं प्रकृते परम् अलक्ष्यं सर्वभूतानां मन्तर बहिर्वस्थितम् मायाजवनिकाच्छन् मज्ञाधोक्षजमव्ययम् न लक्ष्यसे मूलवृषा नटो नाट्य धरो यथा तथा परं हंसानां मुनीनां मरात्मनां भक्तियोग विधानार्थं कथं पश्येम हि स्त्रियः कृष्णाय वासुदेवाय देवकी नंदनाय च नंदगोप कुमाराय गोविंदाय नमो नमः नमः पंकजनाभाय नमः पंकजमालिने नमः पंकजनेत्राय नमस्ते पंकजांघ्रये यथा ऋषिकेश खलेन देवकी कंसेन रुद्धा तिचिरं सुचार्पिता विमोचिताहं च सहात्मजा विभो त्वयैव नाथेन मुहुर्विपत्करात् विशान महाग्नेः पुरुषाद् दर्शना दशत्सहाया वनवास कृच्छ्रुतौ मृधे मृधेनेक महामृथास्रतो द्रोण्यस्त्रितश्चास्म हरेभिरक्षिता विपदः सन्तु नः सर्वत्र तत्र जगद्गुरो भवतो दर्शनं यत्स्याद् पुनर्भवदर्शनम् जन्मेश्वर्यसुत श्री भेदमान मदः कुमान नैर्वाहत्य भिदातुं वै त्वामकिंचन गोचरम् नमो किंचन वित्ताय नृत्तगुणवृत्तये आत्मारामाय शान्ताय कैवल्यपतये नमः मन्ये त्वां कालमीशानमनादिधरं विभुं समं चरन्तं सर्वत्र भूतानां यन्मिथ कलि न वेद कश्चित् भगवंश्च कीर्सितं तवेह मानस्य नृणां विडम्बनम् न यस्य कश्चित् दयितोऽस्ति कश्चित् द्वेष्यश्च यस्मिन् विषमामतुर्नृणां जन्म कर्म च विश्वात्मन् जश्याकर्तुरात्मनः तिर्यं ऋषिषु याद सु तदत्यन्त विडम्बनम् गोप्यादे त्वयि कृतागसीदामतावत् याते दशार्षु कलिलाञ्जनसन्धमाक्षम् वक्त्रं निनीयभयभावनास्तितश्च श्यामां विमोहयति भीरपि यद्बिभेति केचिदाहुरजं जातं पुण्यश्लोकस्य कीर्तये
यदो प्रियशान्वाय मलयशीव चंदनम् अपरे वसुदेवस्य देवक्यां याचितो भ्यगात् अजस्तुमस्य क्षेमाय वधाय च सुरद्विषाम् भारावतारायण्यै भुवो नाम इवो दधौ सीदन्त्या मूलिभारेण जातो ह्यात्म भुवार्थितः भवेस्मिन् किल श्यमानानां विद्याकामकर्मभिः श्रवण स्मरार्हाणि करिष्यन्निति केचन श्रवणन्ति गायन्ति गणन्त्यभीषणशौ स्मरन्ति नन्दन्ति तवेहितं जनाः तवेव पश्यन्त चिरेण तावतं भव प्रवाहो परमं पदाम्बुजम् अभ्यर्थनस्त्वं स्वकृते हित प्रभो जिहाससि सुहृत् सुहृदोऽनुजीविनः येषां न चान्यद् भवतः पदाम्बुजात् परायणं राजसु योजितां हसाम् के वयं नाम रूपाभ्यां यदुभि सह पाण्डवः भवतो दर्शनं यर्हि ऋषिकाणामिवेशितुः नेयं शोभिष्यते तत्र यथेदानीं गदाधर तत्पदैरङ्किता भाति स्वलक्षण विलक्षितः इमे जनपदाः श्रद्धा सुपक्वौषधिविरुधः वनाद्रिनद्युदन्वन्तो हेधन्ते तव वीक्षितः अथ विश्वेश विश्वात्मन् विश्वमूर्ते स्वकेषु मे स्नेहपाशमिमं छिन्धि दृढं पाण्डुषु विष्णुषु त्वयि मे अन्यविषया मद्यर्मधुपते स्वकृत् रतिमुद्वहता दद्धा गङ्गेयोघ मुदन्वती श्रीकृष्ण कृष्ण सकृष्ण यस्रभावनेत्रग राजन् वंशदहनानवर्गवीर्य गोविन्द गोद्विसुरातिहरावतार योगेश्वरा तिलगुरो भगवन् नमस्ते।